सर्वमेतत् ऋतं मन्ये यन्मां वदसि केशव न हि ते भगवन् व्यक्तिं विदुर्देवा न दानवाः सर्वमेतद्ऋतं मन्ये यन्मां वदसि केशव न हि ते भगवन् व्यक्तिं विदुर्देवा न दानवाः. O Keshava, I accept all these truths that you have told me. O Lord, neither the gods nor the demons know you. स्वयमेवात्मा नात्मानं वेथत्वं पुरुषोत्तम भूतभावन भूतेश देवदेव जगत्पते स्वयमेवात्मनात्मानं वेत्थत्वं पुरुषोत्तम भूतभावन भूतेश देवदेव जगत्पते. Surely you alone know yourself, by yourself, O perfect one, the origin of being, O Lord, of being, O God of gods, O Lord of the world. वक्तुमर्हस्य शेषेण दिव्याह्यात्मा विभूतयः याभिर्विभूति भिर्लोकान् इमां स्त्वं व्याप्य तिष्ठसि वक्तुमर्हस्य शेषेण दिव्याह्यात्मविभूतयः याभिर्विभूतिभिर्लोकान् इमां स्त्वं व्याप्य तिष्ठसि. Only you can describe in detail your divine glories, by which you pervade this universe. कथं विद्या महं योगिं त्वां सदा परिचिन्तयन् केषु च भावेषु चिन्त्योऽसि भगवन्मया
कथं विद्यामहं योगिं स्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया How may I know you by contemplation? In which form should you contemplate on you, O Lord? विस्तरेणात् मनोयोगम् विभूतिं च जनार्दन भूय कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम् विस्तरेणात्मनो योगम् विभूतिं च जनार्दन भूय कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम् Tell me in detail of your powers and glories, O Janardana. Again, please tell me for myself satisfaction, as I do not try of hearing your sweet words. श्रीभगवानुवाच श्रीभगवानुवाच हन्त ते कथयिष्यामि दिव्याह्यात्म विभूतयः प्राधान्यतः कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे श्रीभगवानुवाच हन्त ते कथयिष्यामि दिव्याह्यात्मविभूतयः प्राधान्यत कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे Krishna says, yes, so Guru Shrestha, I will talk to you surely of divine glories, but my only main ones, as there is no end to the detail of my glories. अहमात्मा गुडाकेश सर्वभूता क्षयस्थितः अहमादिश्च मध्यं च भूतानाम् अन्त एव च अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमादिश्च मध्यं च भूतानामन्त एव च I am the spirit of Gudakesha, situated
आदित्यानाम् अहं विष्णुर् ज्योतिषां रविरंशुमान् मरीचिर् मरुतामस्मि नक्षत्राणाम् अहं शशी आदित्यानामहं विष्णु ज्योतिषां रविरंशुमान् मरीचिर्मरुतामस्मि नक्षत्राणामहं शशी Of the Adityas I am Vishnu. Of the luminaries I am the bright sun. Of the Maruts I am Marichi. Of the Nakshatras I am the moon. वेदानां सामवेदोऽस्मि देवानाम् अस्मि वासवः इन्द्रियाणाम् मनश्चास्मि भूतानाम् अस्मि चेतना वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना Of the Vedas I am Samaveda. Of the gods I am Indra. Of the senses I am the mind. And in living beings I am the consciousness. रुद्राणाम् शङ्करश्चास्मि वित्तेषु यक्षरक्षसाम् वसूनाम् पावकश्चास्मि मेरुशिखरि नामहम् रुद्राणां शङ्करश्चास्मि वित्तेषु यक्षरक्षसाम् वसूनां पावकश्चास्मि मेरुशिखरि नामहम् Of the Rudras I am Shankara, and of the Yakshas and Rakshasas I am Kubera, god of wealth. Of the Vasus I am fire, and of the peaks I am Meru. पुरोधसाम् च मुख्यं माम् विद्धि पार्थ बृहस्पतिम् सेनानीनाम्
स्कन्दः अहं स्कन्दः अहं स्कन्दः सरसामस्मि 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 सागरः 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 पुरोधसां च मुख्यं मां विद्धि पार्थ बृहस्पतिं सेनानीनामहं स्कन्दः सरसामस्मि सागरः Of the priest understand, O Partha, I am the chief Brihaspati. Of the warriors I am Skanda. Of the water bodies I am the ocean. महर्षीणां Maharshinaam भृगुरहं Briguraham गिरामस्म्ये Giramasmye कमक्षरं Kamaksharam यज्ञानां Yajnanam जपयज्ञोऽस्मि Japayajñosmi स्थावराणां Stavaranam हिमालयः Himalayah महर्षीणां भृगुरहं गिरामस्म्येकमक्षरं यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः Of the great sages I am Bhrigu. Of the vibrations I am the Om. Of the sacrifices I am the chanting of holy names. Of the immovable objects I am the Himalayas. अश्वत्थ Ashwatha सर्ववृक्षाणां Sarvavrikshanam देवर्षीणां Devarshinam च नारदः Chanaradaha गन्धर्वाणां Gandharvanam चित्ररथः Chitrarataha सिद्धानां Siddhanam कपिलो मुनिः Kapilo Munihi अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः Of all the trees I am the banyan, and of all the sages of the gods I am Narada of the Gandharvas. I am Chitraratha, the seller of the realized souls. I am sage Kapila. उच्चैश्रवसम् Uchchai अश्वानां Ashvanam विद्धि माम Viddhi mama अमृतोद्भवम् Amritodbhavam ऐरावतम् Airavatam गजेन्द्राणां Gajendranam नराणां च नराधिपम् Chanarajipam उच्चैश्रवसमश्वानां विद्धि माम